तपेदसे सुनभावसोमभराति यतो नितः त्रिवेदः स नः पर्षददुर्गानि विश्वानावेव सिन्धुं धुरिताच्चिग्निः तामग्निवर्णां तपसा ज्वलन्तीं मयि लोचनीम् धर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः आग्ने त्वं पारयानं यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वाः तोश्च पृथिवी बहुला न पूर्वे भवतोकायतनया यशिं यो विश्वानि नो दुर्गः जातवेदः सिन्धुं नलावाधुरितानि वर्षीन् अग्ने अत्रिवन्मनसा गुणानोऽस्माकं भोज्यपिता तनूनाम् आरोग्यता प्रसादसिद्धिरस्तु उत्तरोत्तर उत्तमजन्मप्राप्तिरस्तु तथास्तु शुभम्